अथ श्री सूर्य कवचम् भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा
सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पात्वुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पात्वुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः।
तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां
पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः
चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा
वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः
कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य
दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्
क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पात्वुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पात्वुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं
यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः
सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रं चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु
गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वुरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सर्वप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति।